सर्वे उत्तिष्ठन्तु न्यायाधीश आगच्छति। ऑर्डर ऑर्डर उपविश्यन्तु। अद्यतनः विषय अस्ति किं कृत्रिमबुद्धि मानवकल्याणाय अस्ति वा विनाशाय। मान्यवर, येषां कृतिबुद्धिः चोरा अस्ति, येषाम् अस्माकं कला चोरयति, अस्माकं चिन्तनं नाशयति। सत्यम्, अहम् आशावधीं चित्रं रचयामि। एतत् यन्त्रं तु शनेन करोति। मम मौलिकतः कुत्र? प्रतिवादः एतत् केवलं सहाय्यं करोति, वैद्यान् न पृच्छन्तु। महोदय, एषा बुद्धिः रोगपरीक्षेण अचूकं साहाय्यं करोति। अनेन बहवः प्राणाः रक्षिताः। किन्तु मम रोजगार गतः। यन्त्राणि कार्यं कुर्वन्ति। वयं किं कुर्मः? यन्त्रं, त्वं किं वदसि? वद, त्वं कः? अहं न शत्रु न च मित्रम्। अहं केवल दर्पण अस्मि। तत् यत् मानव ददाति तत् अहं दर्शयामि। यत्र भावना नास्ति, यत्र विवेकः नास्ति। शान्तम् उभयपक्षं चित्वा मम निर्णयः अस्ति। कृत्रिमबुद्धिः शस्त्रम् इव अस्ति। यदि विवेकहीनः उपयुक्ते तर्हि विनाशः, यदि विवेकवान् उपयुक्ते तर्हि विकासः। उपयोगः मानवस्य हस्ते अस्ति। न्यायालय समाप्तः।